अद्य शिक्षकदिवसः। आचार्यमहोदयः कक्षां प्रविशति। शिष्याः गुरुवन्दनां कुर्वन्ति। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरुवे नमः। अहो, अतिमधुरः स्वरः। वत्साः, भवन्तः जानन्ति किम् अत्र कस्मै प्रणामः क्रियते? तस्मै श्रीगुरवे नमः। अत्र तु गुरवे एव प्रणामः क्रियते। शोभनं। गुरुः इति शब्दस्य को अर्थः? ननु आचार्य एव। शोभनं। परं भवन्तः जानन्ति किं गुरुः शब्दस्य अन्येपि अर्थाः भवन्ति। किम् अस्य अन्येपि अर्थाः भवन्ति? आम्, शब्दार्थं दृष्ट्वा वदन्तु। ज्ञानवृद्धः, आदरणीयः, गरिष्ठः। आम्, ज्ञातव्यं यत् ज्ञानवृद्धः यदि बालोऽपि स्यात् सोऽपि पूजनीयः। आम्, अस्माभिः पठितमपि। अष्टावक्रस्तु 12 वर्षीय एव आसीत्, परन्तु सर्वैः वन्द्यः जातः। साधु। एवं युष्मासु अपि कश्चित् स्वविद्यया ज्ञानेन च गुरुः भवितुं शक्नोति। किं सत्यम्? आम्, श्रावयामि एकां कथां, यत्र वानराणां वरिष्ठस्य यूथपतेः उपदेशम् अवमत्य वानराः दुःखिनः भवन्ति।